पश्चिमे दिग्भागे प्रभवादिषष्ठी संवत्सराणाम मध्ये अस्मिन् वर्षे कालयुक्तनामाब्द संवत्सरे श्री सूर्ये याम्यायणे याम्यगोलः शरद ऋतौ मासानां मासोत्तमे मासे माङ्गल्यप्रदमासे शुभे मार्गशीर्षमासे कृष्णे पक्षे कृष्णपक्षीया अद्य द्वितीयायां महापर्वणपुण्यतिथौ भृगुवासराणविदायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये शेषे शुक्रः शु यथा यथा राशिस्थान स्थिते सुदत्तो एवं ग्रह गुणगण विशेषण विशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः स्वस्वगोत्रनामधेयः। बोलिएगा मम आत्मनः श्रुति स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त पुण्यफल प्राप्त्यर्थम कायिक वाचिक मानसिक संसारिक सांसार्गिक ज्ञात अज्ञात सर्व दोष आप शमनार्थम शरीरे आरोग्यता प्राप्त्यर्थम मनसे ईप्सित सकल कामनायाः सनसिद्ध्यर्थम श्री गंगा देवी सुप्रसन्नार्थं च अद्य बहुभिः ब्राह्मणैः सह मातेश्वरी गंगा देवी पूजनमहं करिष्ये। तत्रादौ निर्विघ्नदासनसिद्ध्यर्थं मादौ गणेशयम्बिकयोः स्मरणं च करिष्ये। ॐ गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसु मम आहमदानि गर्भधमा त्वमदासि गर्भधं मा अम्बे अम्बिके बालिकेन मानयति कश्चन स षष्टि स्वकः सुभद्रिकां कम्बीलवासिनीं मा ध्यानं समर्पयामि। श्रीगणेशाम्बिकाभ्यां नमः। ध्यानार्थे पुष्पाणि समर्पयामि। मातेश्वरि गंगा देवी पूजनम् अथ ध्यानम। नमो दिव्ये महादिव्ये शिवायै सततं नमः। नमः प्रकृति भद्रायै निहदा प्रणदास्मदां। ध्यायि ध्यानं समर्पयामि। मातेश्वरि गंगा दिव्ये नमः। एतानि पाद्यम् अर्घ्यं मुखे सर्वाङ्गे स्नानीयं जलं समर्पयामि। यथ पयस्नानम्। ॐ पयः पृथिव्यां पयवो खदेहुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु।